नमात्मने नमः अथ पञ्चमोऽध्यायः कर्मसंन्यासयोगः अर्जुन उवाच संन्यासं कर्मणा कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहीषु निश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसंन्यासी यो न त्वेषि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बालाः प्रवतन्ति न पण्डिताः एकमप्यासितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तत्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाभागो दुःखमार्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म दशिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येद तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् कच्छन् स्वपन् श्वशन् प्रपलन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयत् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रविमाभसा कायेन मनसा बुद्ध्या केवलैरेन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वामशुद्धये युक्तः कर्म फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी अयुक्तकामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्ध्यस्यास्ते सुखौवशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजद प्रभुः न कर्म फलं संयोगम् स्वभावस्तु प्रवर्तते नाधत्ते कस्यचित् पापं न चैव सुकृतौ विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तत् ज्ञानं येषां दासितमात्मनः तेषामाधित्यवज्ञानं प्रकाशयति तत्परम्
तद्बुद्धयस्तथास्मानः तन्निष्ठास्तत्परायणाः कच्छन्त्य पुनरावृद्धिं ज्ञाननिर्धूतः कल्मषाः विद्या विनय सम्पन्ने ब्राह्मणे कविहस्तिनि शूनि चैव स्वभागे च पण्डिताः समदर्शिनः इहैव दैचिदः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः लभ्रष्येत् परिप्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्भूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसत्तात्मा विद्यत्यात्मनि यत् सुखम् स्वर्ब्रह्मयोगयुक्तात्मा सुखमक्ष्यमश्नुते ये हि संस्पर्शजा मोहाः दुःखयो नयेव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हैयः सोढुम् प्राक् शरीर विमोक्षणात् कामक्रोधद्भवौ वेगम् सयुक्तः सुखी नरः योऽन्तः सुखोदररामः स्मः तथा दज्जयोधिरेव यः स योगी ब्रह्म निर्वाणम् ब्रह्मबोधोऽधि गच्छति लभन्ते ब्रह्म निर्वाणम् ऋषयः क्षीणकल्मषाः चिन्नद्वैताय दामानः सर्वभूतहितोप्रथाः कामक्रोधवियुक्तानां यदि नायत चेतसाम् अभिधो ब्रह्म निर्वाणम् वर्तते विदितात्मनाम् लभर्षान् कृत्वा बहिर्वाघयामान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरसारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगते चाभयक्रोधः यस्तथा मुक्त एव सः भोक्तारैयज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः सर्वं कृष्णार्पणमस्तु।